गच्छति नत्यस्नातस्तु जोगसि नन्ददैकान्तमास्नतो नताति स्वप्नशीलस्य जागृतमेव चार्चना युक्तदेशस्य कर्मसु युक्तस्वप्ना भवद्भश्च योगभवति दुःखः भूमि सदा विनयसंस्थितो आत्मनेवावतिष्ठते निःस्पृहः सर्वकामेभ्यो युक्त इत्युच्यते तदा राजेश्वरी महिमान् विमले सदा सुखकरी श्रीचक्रराजेश्वरी प्राणकरी सदा शिवकरी कैवल्यलोलोपे नानाचित्तविचित्तभूषणधरी कारुण्यपूर्णेश्वरी कुमारी करुणामयी त्रिलहरी लीलात्रिगुहेश्वरी दत्तमेवं वसन्तये जगीनं सुखमुत्तमम् उभयते सन्तरदशम् ब्रह्मभूतमकल्मषम् जगीविजातकल्मषः सुखेन ब्रह्मसंस्पर्शः मत्यन्तं सुखमस्नुते सर्वभूतानि तत्मनि इच्छते जगजगदात्मा